नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। यात्रिकानां संख्याबाहुल्ये बृहत्तमविमानपत्तनस्थानमिति ख्यातिं मुहुरपि प्राप्य दुबाई अन्ताराष्ट्रीयविमानपत्तनसङ्घः 24,000-द्विसहस्रतमे वर्षे अधीनवर्षात् अपेक्षया 6.1% वर्धयित्वा 92.33 दशलक्षं यात्रिकान् स्वागतीकृत्य एव दुबाई अन्ताराष्ट्रीय विमानपत्तनस्थानं चरित्रविजयम् अलभत। केरळराज्य BJP नेतारं श्री सदानन्दमहोदयं राज्यसभाङ्गत्वेन राष्ट्रपति महाशय निरदिशत्। 94-19-विंशतिशततमे वर्षे जनवरी मासस्य 25 दिने रात्रौ स्वगृहगमनवेलायां CPIM प्रवर्तकानाम् आक्रमणे अस्य द्वावपि पादौ विनष्टं गतौ आस्ताम्। ततः परं त्रिशूर जिल्लायाम् उपाध्याय नाम्ना आगतः सः कर्मणः विरमितः आसीत्। सजीव संघपरिवार संघे प्रवर्तनं कुर्वन् सः समीपकाले राज्यस्तरीय नेतृत्वे आगतः आसीत्। RSS नेतृत्वस्य परिपूर्ण निर्देशानुसारेण एव अस्य नूतन स्थानलब्धिः इति मन्यते। धन्यवादः।